ओम श्री हस्ते श्रीमन्महागणाधिपतये नमः। वामहस्ते अक्षतान् गृहीत्वा नमः का उच्चारण कर देंगे, सीधे अपने इसमें। ओम श्रीमन्महागणाधिपतये नमः। ओम लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। ओम अभिषेक कर्मणा स्वास्थ्य स्वास्थ्य लाभ लाभ काम। న్యముచ్చ श्री षोडशमातृका देवीभ्यो नमो नमः। पुष्पमाल्यम् ओम ओखधेः प्रतिमोदवं पुष्पवती प्रसूवरे असवा इखवद्वरे रुधः पारजिष्णवः। पुष्पमाल्यं समर्पयामि। पुष्पमाल्यान्तुद्रणगाभ्यां नमो नमः। दुर्वाङ्कुरां काण्डात् परोहन्ति परुखः परुखस्परि एवानो दूर्वे प्रतनुसहस्रेण सतेन च। श्रीमन्महागणाधिपतये नमो नमः। श्रीद्रणगाभ्यां नमो नमः। इत्र शाधनं परमार्धेनुच्चार्य विशेषतः सुगन्धितैल्यं मात्रं वाकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् नमो बिल्बिने च कवचिने च नमो वर्मिणे च वरुथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च। गौरी गणपतिर्देवीभ्यो नमो नमः। पाम्पते वरुणाय नमो नमः। षोडशमातृकेभ्यो नमो नमः। धूरषे धूर्वधूर्वन्तन् धूर्वतन् योऽस्मान् धूर्वतितन् धूर्वयं वयं धूर्वा महादेवानामस्नितमगुं सुनितमं पपरितं दुष्टतमं देव्यहूतमं चन्द्रमा मनसो जातृचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। धूपं दीपं दर्शयामि आघ्रापयामि समर्पयामि। आचमन्निकेन जलं समर्पयामि। आचमन्निकेन जल उपरान्तेन हस्तौ प्रक्षालनं समर्पयामि। हस्तौ प्रक्षालनान्ते नैवेद्यं निवेदितम्। आशीदन्तरिक्षगुंशेष्णोर्द्योः समवर्तत पृथिव्याम्भोविदृशः श्रोत्रान् तथा लोकान् आकल्पयन्। यत्पुरुषेण हविखा देवा यज्ञमतन्वद वसन्तोऽस्यासीराज्यं ग्रीक्म इदमः सरध्यविः। नैवेद्यं निवेदयामि। ताम्बूलं समर्पयामि। आचमन्निकेन जलं समर्पयामि। स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा विद्यात्मन्यं समर्पयामि। हिरण्यगर्भः समवृत्यत्याग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीं ज्यामुते मा कस्मै देवाय हविखा विधिं। द्रव्यदक्षिणां समर्पयामि। द्रव्यदक्षिणान्तेः प्रार्थनापूर्वकं नमस्कृत्वा विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय शकलाय जगद्विताय नागान् श्रुतयज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। श्री विघ्नेश्वर देवेभ्यो नमो नमः। क्षमा प्रार्थना नमस्कृत्वां समर्पयामि। नमस्ते स्फटिका प्रभाय सुश्वेतहाराय सुमङ्गलाय सुपासहस्राय शशासनाय जलाधिनाथाय नमो नमस्ते। य नमो नमस्ते। प्रणमामि पुनः पुनः। और अपने मुखे ते ताम्बूलम् नयनयुगले काज्वलकला ललाटे काश्मीरम् विलसति कले मौक्तिकलतां स्फुरन् काञ्ची शाटी पृथुतटिहटे हाटकमया भजामि त्वं गौरी नगपति किशोरी किशोरी गौरी गणेश करुणा देवता षोडश मातृका देवेभ्यो तां नमः। कामः सोना रख लेंगे सामने। चलिए पुनः हाथों पे अक्षत पुष्प रख करके माँ सप्तकृत मातृका मैया का ध्यान लगाना है। सबका ध्यान साथ में और साथ में पूजा। रखिए सामने। हाथ में पुनः अक्षत पुष्प ले लें। उसको रख दो थोड़ा ऐसे। ॐ गणादीपं नमस्कृत्यं नमस्कृत्यं पितामह विष्णुरुद्रश्रियं देवी वन्दे भक्ताय सरस्वतीं स्थानाधिपं नमस्कृत्यं ग्रहणार्थं निशाकरं कर्णीधर्मसम्भूतं श्रीपुत्रं बृहस्पतिं दैत्याचार नमस्कृत्यं सूर्यपुत्रं महाग्रहं राहुकेतुं नमस्कृत्यं यज्ञारम्भे विशेषतः सक्राद्य देवता सर्वा मनुश्चैव तपोधनान् गर्गमुनि नमस्कृत्यं नारदं मुनिसत्तमा विशिष्टमुनिनार्दूला विश्वामित्रं गोलिभं व्यासमुनि नमस्कृत्यं सर्वशास्त्रविसादरं विद्यादाकये मुन्यो आचार्य तपोधना तान् सर्वान् प्राणमेयं यज्ञराक्षाकरान्तादा। मौली धागा को गौरी गणेश के चरणों में अर्पित कर दो। जहाँ जहाँ मैं इशारा करूँगा आपको दो लास्ट बार में पूरा लेके ये सीधा होता है पूरा। ओम पूर्वे रक्षतु वाराह गाग्नेया गरुड़ध्वजा दक्षिणे पद्मनाभस्तो नैऋत्यां मधुसूदना पश्चिमे पातु गोविंदा वाव्यायां तु जनार्दना उत्तरे श्रीपति रक्षे देश्यां तु हुमेश्वरा ऊर्ध्वनं गोर्धनु रक्षे हाथोश्चैनाचे सर्वदा। नीचे छोड़ दो थोड़ा लेके। प्रणाम कर लो दसों दिशाओं को। चलिए अक्षत पुष्प ले लें। अक्षत पुष्प ले। सप्तर्घित मातृका जो श्री लिखा है ना, उन्हीं का ध्यान करें। सप्तर्घित मातृका का यः श्री स्वयं सुकृतिनां भवनेष्वलक्ष्मी पापात्मनां कृतधियां हृदयेश बुद्धि श्रद्धां सतां कुलजना प्रभवस्य लज्जां त्वां त्वां नतः स्म परिपालय देवि विश्वं मां वरवस्वाहा। श्री सप्तघृतमातृकायै नमो नमः। ध्याय ध्यानं समर्पयामि। ध्यानान्ते अक्षतपुष्पं मा समर्पयामि। पुनः हाथ में अक्षत पुष्प ले लें। चतुष्षष्ठी श्री महाकाली महालक्ष्मी महासरस्वती मैया का ध्यान करें। विद्योद्दामम संवृतां मिगपतिं कन्दस्थितां भीषणां कन्याभिकरबालकेटविलसदस्ताभिरासेविताम् अक्षस्त्रपरुषं गदेषु कुलिशां दण्डं सुतेञ्जं जिला हस्ते चक्रगदाशिकेटविशिखां गूढं तर्जनी। ॐ भूर्भुवः श्री चतुष्षष्ठी योगिन्ये नमो नमः। ध्याय ध्यानं समर्पयामि। ध्यानान्ते अक्षतपुष्पं मा समर्पयामि। पुनः हाथ में अक्षत पुष्प ले ले। आदित्य आदि नवग्रह देव मंडल का ध्यान करें। सूर्यं सौर्यमथेन्दुरोजपदवीं शन्मङ्गलां मङ्गला सद्बुद्धिश्च बुधो गुरुश्च गुरुतां शुक्रां सुखां संसनें राहुर्बाहुबलं करोतु गततां केतुकलस्य गतिं नित्यां प्रीतिकरा भवन्तु मम ते सर्वे रुकूलाग्रह सर्वे प्रसन्नाग्रह। आदित्यादि नवग्रह मंडल देवताभ्यो नमो नमः। ध्याय ध्यानं मा समर्पयामि। पुनः हाथ में अक्षत पुष्प लेकर भगवान क्षेत्रपाल भगवान का ध्यान करें। ॐ देवो देवमुनीन्द्र भवनपतयो दानवः सर्वसिद्धदा यक्ष राक्षसी नागगर्मुखा गायुकदेवा देवा डाकिन्यो देववेषवा हरिपतयो मातरो विघ्ननाथ प्रेता भूता पिताश्च प्रिवनका नागराधिपापालाः। ॐ भूर्भुवः स्वाहा। श्री क्षेत्रपालाय नमो नमः। ध्याय ध्यानं मा समर्पयामि। ध्यानान्ते अक्षतपुष्पं मा समर्पयामि। पुनः हाथ में अक्षत पुष्प ले लें। भगवान नारायण का ध्यान करें। सर्वतोभद्र प्रधान पीठ का ध्यान करें। ॐ महाशान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगवृद्ध्यानुगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं सर्वलोकैकनाथं मां भूर्भुवः। श्री सौत्रभद्रमंडल देवताभ्यो नमो नमः। ध्याय ध्यानं समर्पयामि। ध्यानान्ते अक्षतपुष्पं मा समर्पयामि। पुनः श्वेत अक्षत लेकर भगवान सांब सदाशिव का ध्यान। वन्दे देव उमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नकभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियां वन्दे भक्ताञ्जनं च वरदं वन्दे शिवां शङ्करम्। ॐ भूर्भुवः स्वाहा। श्री एकलिङ्गतो भद्रमण्डलदेवताभ्यो नमो नमः। ध्याय ध्यानं समर्पयामि। ध्यानान्ते अक्षतपुष्पाणि समर्पयामि। अथ एकतन्त्रेण पूजनं माह। सभी में जल छोड़ दे। हरि ओं देवशतवाशपितुः वृष्वेश्विनोर्बाहुभ्यां पुष्णो हस्ताभ्यां मा पाद्योपाद्यं समर्पयामि। हस्त्योर्घ्यं समर्पयामि। आचमन्यं जलं समर्पयामि। स्नानीयं जलं समर्पयामि। सर्वोपचारार्थे चतुर्थाचमन्यं जलं समर्पयामि। उपरान्तेन पञ्चामृतेन स्नानं। पञ्चनद्यः सरस्वतीर्मपीयन्ति स्तोत्रसः सरस्वती तु पञ्चधासो देशे अभवत् सरितः। पञ्चामृतं स्नानं समर्पयामि। पञ्चामृतेन स्नानयान्ते शुद्धोदिकेञ्जले स्नानं मा शुद्धवालः सर्वशुद्धवालो मणिवालस्ते अस्मि श्वेताः श्वेताक्षोरुडसे रुद्राय पशुपतये कारणाश्याम अपलिप्ता रौद्रा नभो रूपाः पार्जन्याः। शुद्धोदकेन स्नानं समर्पयामि। शुद्धोदके स्नानयान्ते वस्त्रोपवस्त्रं मा युवा सुवासा पर्वीतगात् उश्रेयान् भवति जायमानः तं धीराशकवयः उन्नयन्ति स्वाध्वो मनसा देव्ययन्तः। वस्त्रोपवस्त्रं समर्पयामि। वस्त्रान्ते आश्वन्यं जलं समर्पयामि। आश्वन्यं जलोपरान्तेन यज्ञोपवीतं मां यज्ञोपवीतं परमं पवित्रं प्रजापतिर्या सहजं पुरस्तात् आयोंशमुग्रां प्रतिमोञ्च शुभ्रां यज्ञोपवीतं बलमस्तु तेजा यज्ञोपवीतेन समर्पयामि। यज्ञोपवीतान्ते आचमन्यं जलं समर्पयामि। आचमन्यं जल उपरान्तेन सर्वोपचारार्थे गन्धं समर्पयामि। ॐ त्वां गन्धर्वा अखनंस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजा विद्वान् यक्ष्माद्यमुच्यत। सर्वोपचारार्थे चन्दनानुलेपनं समर्पयामि। चन्दान्ते सिन्दूरं मा सिन्दोरिव प्रार्थ्वनो सुघनासोऽवातप्रमीयः पतयन्ति जफाघृतस्य धारा अरुणो न वाजी काष्ठाभितन्तुमिर्भिः पिन्वमानवः। सर्वोपचारार्थे गन्धं समर्पयामि। गन्धान्ते अक्षतपुष्पाणिं समर्पयामि। ॐ अक्षन्नमीमदन्तायवप्रियाय दुःखता स्तोखता स्वभानवो विप्राणविष्ठयामति योचानविन्द्रते हरिः। अक्षतं समर्पयामि। अक्षान्तेः ओखधिः प्रतिमोद्ध्वं भुक्भवति प्रसूवरि अस्वाजित्सविद्विरुदः पारजिष्णवाः। पुष्पं समर्पयामि। पुष्पमाल्यां समर्पयामि। माल्यादीनि सुगन्धीनि माल्यत्यादीनि वै प्रभो मया हृतानि पुष्पाणि पूजार्थां प्रतिगृह्यतामहिरिव भोगैः प्रजेतिं बाहुञ्जाया हेतिं परिबाधमानः हस्तग्नो विस्वन्वायुधानि विद्वान् पुमा पुमागुंशं परिपातु विश्वतः। सर्वोपचारार्थे गन्धक्षत्पुष्पाणि समर्पयामि। गन्धक्षत्पुष्पान्ते सुगन्धिद्रव्यं ॐ काण्डात् काण्डात् परोहन्दे परुकः परुखस्वरे एवानो दुर्वे प्रतनु सहस्रेण शतेन च। दुर्वाङ्कुरान् समर्पयामि। दुर्वाङ्कुराणान्ते बिल्वपत्रं मा नमो बिल्बिने च कवचिने च नमो वर्मिणे च वरुथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्र्यायुधं त्रिभजनं पापसंहारं बिलपत्रां शिवार्पणम्। आवाहितमण्डलेभ्यो नमो नमः। सर्वोपचारार्थिकं दक्षतपुष्पाणिं समर्पयामि। दुर्वाकुराणां समर्पयामि। बिलपत्राणिं समर्पयामि। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा ऊर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। दूरशि दुर्वदुर्वन्दन् दुर्वतञ्जोऽस्मान् दुर्वतितं दुर्वयं वयं दुर्वा महादेवानामग्निवनितमगुंसनितमं पवित्रमं जुष्टतमं देव्यहूतमं मा। अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा सूर्यो ज्योतिर्ज्योतिः सूर्यः स्वाहा अग्निवर्चो ज्योतिर्वर्चः स्वाहा सूर्यो वर्चो ज्योतिर्वर्चः स्वाहा चन्द्रमा मनसो जातृशिक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखा जग्निरजायतः। धूपं दीपं दर्शयामि। आघ्रापयामि समर्पयामि। जलेन आचमन्यं समर्पयामि। जलेन आचमनीयान्ते हस्तौ प्रक्षालनं समर्पयामि। हस्तौ प्रक्षालयान्ते नैवेद्यं निवेदितम्। नित्यानन्दकरी पराभयकरी सौन्दर्यरत्नाङ्गरी निर्धूतागिरघोरपावनकरी प्रत्यक्ष माहेश्वरी प्रालेयाञ्चनवंशपावनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्पूर्णेश्वरी अन्नपूर्णे सदापूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थां भिक्षां देहिं च पार्वतीं माता च पार्वतीं देवीं पिता देवो महेश्वरा बान्धवा शिवभक्तश्च स्वदेशो भुवनत्रयं नाभ्या आसीदन्तरिक्षकुं शेषुणोर्द्यौः समवर्तत पृथिव्या भूप्रदिशः श्रोत्रात् तथा लोकान् अगल्पयन्न। शर्करा खाड्यानि दधि क्षीरघृतानि च आहारं भक्षभोज्यं च नैवेद्यं प्रतिगृह्यतां नैवेद्यं निवेदयामि। नैवेद्यान्ते ताम्बूलं माजपुरुषेण विखादेवायग्रमातन्वदा वसन्तो स्यात् सीदाज्यं ग्रीष्म इदमः सरध्यविः। नैवेद्यं निवेदयामि। आचमन्यं जलं समर्पयामि। ओम प्राणाय स्वाहा, पानाय स्वाहा, समानाय स्वाहा, उदानाय स्वाहा, व्यानाय स्वाहा। मध्ये मध्ये पाणीय उत्तरापोषणं जलं समर्पयामि। नैवेद्यान्ते आचमन्यं जलं समर्पयामि। उत्तरापोषणं जलं समर्पयामि। मुखे आचमन्यं जलं समर्पयामि। द्रव्य छोड़ देंगे। हिरण्यगर्भः समवर्तति अग्रे भूतस्य जातः पतिरेक आसीत्। सदाधार पृथिवीं द्यामुते माक्स्मै देवाय हविखा विधिं मा हिरण्यगर्भगर्भस्थं हेमबीजं विभावशो अनन्त्यपुण्यफलमदः शान्तिं प्रियक्ष मे। आवाहितमण्डलेन द्रव्यदक्षिणां समर्पयामि। द्रव्यदक्षिणान्तेः पुष्प। हाथ में अक्षत पुष्प लेकर सभी आवाहित देवता से प्रार्थना करो, नमस्कार करें। जिघ्नेन जिघ्नमयजन्तदेवास्तानि धर्माणि प्रथमान्यासन्नाते हनागं महिमानः सचन्द्र यत्र पूर्वे साध्याः सन्ति देवः। ओम भूर्भुवः स्वाहा। सर्वे आवाहित देवी देवताभ्यो नमो नमः। प्रार्थना पूर्वक नमस्कारं करोमि। नंदकोटि प्रणमामि पुनः पुनः। प्रेम से बोलो आवाहित देवी देवताओं की की जय। सभी में जल छोड़ दो। अनया कृतया पूजाया ते सर्वे आवाहित देवी देवताभ्यो पूजनं प्रियन्तां नमामः। दोनों दो दो ना, इधर का दो दो ना। नीचे थोड़ा जल लेके थोड़ा पीछे आ जाएंगे। ऐसा हल्का गोल करके भी बैठ सकते हैं, ऐसे सीधे ही नहीं, हल्का थोड़ा मुड़ा मुड़ा भी। ये क्या दक्षिण हल्का तीर गोल जैसे। भैया पाटे उठा के सामने रखेंगे, ये वाला सूजी वाला पर हाथ रखें, हाथ को बगल रख दें, रख चुके हैं। बीच रखें, देखिए रुद्राक्ष ध्यान वो भैया प्रसाद हटा दें, त्रिशूल हटा देंगे, यहाँ आप सामने रख दें। आप शिव जी उठाएं थोड़ा, हाथ में रखें। और ऊपर हो जाए। अक्षत पुष्प हाथ जोड़ करके भगवान शिव के गणों का ध्यान लगाना है सर्वप्रथम आपको, है ना। हरि ओम आयुगुं पृश्निकमीदसन्मातरं पुरः पितरं च प्रशस्तवः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यचित्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तानो बिर्वशेमहि देव्यहितं यदायुः यं क्रन्दं प्रथमं जायमाना उद्यंसमुवापूरिखातसेनस्य पक्षाहरिणस्य बाहु उपस्ततुभ्यं महि जाते अर्यवर्णं मा कोविदङ्गव्यं मतो यवं चिदधाय पूरं वियुखा इह क्रीडनां भोजनानि ये वर्हिणो नम उक्ते यजन्वने। ॐ असवे स्वाहा विभुस्वे स्वाहा विभुस्तवे स्वाहा गणश्रिये स्वाहा गणपतये स्वाहा विभुसे स्वाहाधिपतये स्वाहा सुस्वाय स्वाहा संगुरूपाय स्वाहा चन्द्रमाय स्वाहा ज्योतिके स्वाहा मलिमुचाय स्वाहा दिवापतये स्वाहा। हरिः ॐ मा नमोऽस्तु सर्पे पुनः अक्षत रखेंगे, पुष्प रखेंगे, बिलपत्र हो बिलपत्र रखेंगे, भगवान नर्मदेश्वर महादेव शाम सदा शिव का ध्यान लगाएंगे। चलिए हाथ जोड़ करके नर्मदेश्वर महादेव का ध्यान लगाएंगे आप। ध्यायेत नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंशं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तातस्तुतिं मम गणे व्याघ्रकृत्तिं वशानां विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं भगवते शां सदाशिवेभ्यो नर्मदेश्वराय महादेवेभ्यो नमो नमः। ध्यायामि समर्पयामि। समर्पित करेंगे भगवान पे। एक बेलपत्र रखेंगे हाथों में और भगवान को आसन प्रदान करेंगे, है ना, बेलपत्र रख करके। ओम याते रुद्र शिवा तनूरघोरा पापकासिनी तया नस्तु संतमया गिरिशन्ताभिचाकषिः भगवते श्रां सदाशिवेभ्यो नर्मदेश्वराय महादेवेभ्यो नमो नमः। आसन निमित्तार्थे बेलपत्राणि समर्पयामि। पाद्य अर्घ आचमन समर्पित करवाएंगे। भगवतेषां सदास्वेभ्यो नमो नमः। यामि खं गिरिशान्तहस्ते बिभृखस्तवे शिवां गिरिदत्तां कुरु माहि कंशेः पुरुखं जगता शिवेन वससा त्वा गिरिसाच्छब्बदामशे तथा नाश्रमितगुंशुमना असत अध्यवक्तो च तधिवक्ता प्रथमो दैव्योऽभिकगा अहिंस सर्वान् स्वधान्यो धराचि पराश्वः। भगवतेषां सदाशिवेभ्यो नमो नमः। पाद्योपाद्यं समर्पयामि, हस्त्योर्घ्नं समर्पयामि, आचमनीयं जलं समर्पयामि, स्नानीयान् जलान् समर्पयामि। स्नानीन जलोपरान्तेन पयः स्नानं। ॐ पयः पृथिव्यां पय ओगधिको पयो दिव्यन्तरिक्षे पयोधाः पयस्वतिः प्रदिशः सन्तु मह्यं। श्रीनर्मदेश्वराय सामसदाशिवेभ्यो नमो नमः। पया स्नानान् समर्पयामि, पया स्नानयान्ते दूतकीयञ्जले स्नानं समर्पयामि। चलिए पयः उपरांत शुद्ध जल से स्नान अर्पण करेंगे। शुद्धोदकेन्द्रले स्नानं समर्पयामि, आस्मिन्नीनं समर्पयामः दधिस्नानं। ओ दधिक्राफ्डो वकारिकं विष्णोरसवाजिनः सूर्भिनो मुखाकरत्प्राणायोगं हितारिखत। भगवते सदाशिवेभ्यो नमो नमः। नर्मदेश्वराय देवेभ्यो नमो नमः। दधिस्नानान् समर्पयामि, दधिस्नानयान्ते शुद्धोदकेन जले स्नानान् समर्पयामि, शुद्धोदकेन जले स्नानयान्ते। अथ घृतेन स्नानं। ॐ घृतमिमिक्षे घृतमसयो निर्घृते श्रितो घृतं स्वधाम अनुस्वधम वावदस्य स्वाहा घृतं वृषभवक्षिहव्यं। श्रीनन्देश्वराय शां सदाशिवेभ्यो नमो नमः। घृतेन स्नानान् समर्पयामि, घृतेन स्नानयान्ते शुद्धोदकजले स्नानं, शुद्धोदकजले स्नानयान्ते। मधुस्नानं। ॐ मधुवातारितायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधि मधुनक्तोषो मधुमतार्थिवगुं रजः मध्योद्यौरस्तु नः पिता मधुमाननो वनस्पतिर्मधुमाम् अस्तु सूर्यः मार्ध्वीर्गावो भवन्तु नः। नर्मदेश्वराय शां सदाशिवेभ्यो नमो नमः। मधुस्नानान् समर्पयामि, मधुस्नानयान्ते शुद्धोदकेन जले स्नानं समर्पयामि, शुद्धोदकजले स्नानयान्ते आचमनीयं जलं समर्पयामि, आचमनीयं जलोपरान्तेन शर्कराय स्नानं। हरि ओं अपागुं रसमुद्यसगुं सूर्यसन्तगुं समाहितं अपागुं रससयोरससन्तं व गृहाणाम्यमुत्युपाय गृहीतो सिन्द्राय त्वा जुष्टं गृहाणं येथेयो निन्द्राय त्वा जुष्टतमं। श्रीनन्देश्वराय शां सदाशिवेभ्यो नमो नमः। शर्कराय स्नानान् समर्पयामि, शर्कराय स्नानयान्ते शुद्धोदकेन जले स्नानम् आचमनीयं जलं समर्पयामि। अथ पञ्चामृतेन स्नानम्। पञ्चन्द्यः सरस्वतीर्मपि अन्ते स्तोत्रसः सरस्वती तु पञ्चधाशो देशेय भवत शरितः। भगवते शां सदाशिवेभ्यो नर्मदेश्वराय महादेवेभ्यो नमो नमः। पञ्चामृतेन स्नानं समर्पयामि, पञ्चामृतेन स्नानयान्ते शुद्धोदकेन जले स्नानं। शुद्धवालः सर्वशुद्धवालो मणिवालस्तयास्विनः श्वेताः श्वेताक्षो रुणर्षे रुद्राय पशुपतये कारणाश्यामा अपरिवृताररौद्रानभोरूपाः पार्जन्याः। शुद्धोदकेन स्नानं समर्पयामि, शुद्धोदकजले स्नानयान्ते गन्धोदकेन स्नानम्। ॐ अगुंशुनाते अगुंशुः प्रच्युतां परुखा परुः गन्धस्ते सोममवतु मदाय रसो। अच्युतः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् भगवतेषां सदाशिवेभ्यो नमो नमः। गन्धोदकेन स्नानं शुद्धोदकेन स्नानं समर्पयामि। महाशम्भवाय च मयोद्भवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च। बीजन्धनुः कपर्दिनो विशल्यो पाण्डव उत अनिशन्यस्य जा इख वा आभूषणिखङ्गतिः। भगवतेषां सदाशिवेभ्यो नमो नमः। भस्मान् लेपनं स्नानं समर्पयामि। विजयपत्राणि स्नानान् समर्पयामि। शुद्धोदकेन जले स्नानम् आपोऽस्मान् मातरः सुधञ्जतो घृतेन नो घृपस्वा पुनन्तो विश्वगुं हिरण्यप्रभवति देवी रुद्रिभाय सुचिरा पुर एमिः। भगवतेषां सदाशिवेभ्यो नमो नमः। शुद्धोदकेन जले स्नानं समर्पयामि। शुद्धोदकेन जले स्नानयान्तेः गङ्गाजले स्नानं गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवामभागं नारायणप्रियमदन्तपदापहारं वाराणशम्बुरपतिं भज विश्वनाथं। गङ्गे च यमुने चैव गोदावरी सरस्वतीर्नर्मदे सिन्धु कावेरी जलस्मिन् सान्निधिं कुरुः। नानापरिमद्वैः जलेन स्नानान् समर्पयामि। स्नानयान्तेः हाँ। रख लीजिए। थोड़ा थोड़ा स्नान करवा दो और जो जो नदी इत्यादि के जो जल रखे हैं आप। गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलस्मिन् सन्निधिं कुरु। भगवते नर्मदेश्वराय शाम्ब सदाशिवेभ्यो नमो नमः। तीर्थाञ्जलं समर्पयामि, स्नानीयञ्जलं समर्पयामि। दिवोचादधिभक्ता प्रथमो देव्योऽभिकक अहिंस सर्वांश्च धान्यो धराचि पराशुवः। श्रीशां सदाशिवेभ्यो नमो नमः। स्नानीयञ्जलं समर्पयामि। स्नानीयञ्जलोपरान्तेनावत् वस्तोदु वस्त्रेण समर्पणं सौजो वसर्पति नीलग्रीभ्यो विलोहितः उतैनं गोपा अदृशन्नजिसन् दृष्टो मृटयार्तिनाः। भगवतीशां सदाशिवेभ्यो नमो नमः। वस्तोदु वस्त्रं समर्पयामि। यज्ञोपवीतेन। यज्ञोपवीतं परमं पवित्रं प्रजापतिर्या सहजं पुरस्तादायुंशमुग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजा शुभगतेषां सदाशिवेभ्यो नमो नमः। यज्ञोपवीतं समर्पयामि। यज्ञोपवीतान्ते आस्मन्यं जलं समर्पयामि। आस्मन्यं जलोपरान्तेन त्रिपुण्डादितिलकं समर्पणं। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनान् मृत्योर्मुक्षेय मां वृतातः शिशां सदा शिवेभ्यो नमो नमः। अक्षन्नमी मदन्तः प्रिया यधूकता हस्तक्नो न विष्ठयामति योजान् विन्द्रते हरिः भगतेषां सदाशिवेभ्यो नमो नमः। श्वेतक्षत् समर्पयामि। श्वेतक्षतान्तेः बिल्वपत्राणिं समर्पयामि। नमो बिल्बिने च कवचिने च नमो वर्मिणे च वरुथिने च मशुदाय च सुदुतेनाय च नमो दुन्दुभ्याय च हनन्याय च। बिल्वपत्राणि समर्पयामि। पुष्पं समर्पयामि। अथ करङ्गन्यासमः। चलिए न्यास करेंगे, तदुपरांत फिर अभिषेक प्रारंभ करेंगे भगवान का। हरिः ॐ मनो ज्योतिर्जुखतामाजस्य बृहस्पतिर्जग्नमिमन्तनोत्वरिष्टं जग्नगुंशमिमन्दधातु विश्वे देवास इह मादयन्ताम्। प्रतिष्ठः ॐ हृदयाय नमः। ॐ अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखा सम्माजभ इव मुजिहानः प्रभानवः शिशितेनाकमक्ष शीर्षे स्वाहा। मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं मा कविगुं सम्राजमतिथिजनानामासन्नपात्रं जनयन् देवः। शिखायैव षट् मर्माणि ते वर्मणा साधयामि सोमस्वराजा वृतेनानुवस्तां मा उरोर्वरीयो वरुणते क्रीडयोतु जन्तन्त्वानुदेवा वदन्तुः कवचाय होम। ॐ विश्वतचक्षुरुतो विश्वतो मुखो विश्वतो बाहुरुत विश्वतिस्वात् शम्बाहुभ्यां धमति सम्पते द्या वा भूमि जनयन् देव एकः नेत्रत्रयाय वौखड। हरि ॐ मा मानस्तोके तनये मान आयुखिमानो गोखुमानो अस्वे खुरीरिकः मानोऽबीरानुद्रभावधीनो रे हविकमन्तः सतमित्वा हवामहे अस्त्राय फट। 3 बार ताली। श्रीशां सदाशिवेभ्यो नमो नमः। श्रीगणेभ्यो नमो नमः। ये वहीं था। घर में है श्रृंगी? हाँ ले आओ एक ठो। दूध अलग आया है क्या? ऐसे रहता है ना वो। गन्ना वो गन्ना रस को छान लो, क्या है उसका कुछ देना। ना इधर डालो। हाँ, एक श्रृंगी में दूध चलने देना और एक पे गजल। सब बुला लो जो जो है बच्चे। धागा जो है ना बाकी जो पहुंचा देंगे। चलिए प्रारंभ करें और भगवान शंकर का ध्यान लगाते रहेंगे आप लोग। तदुसुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। जेन कर्माण्यपसो मणिखिडो जग्ने कृणवन्ति विदधे कुधीरा जक्षपूर्वं जक्षमन्तः तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु जस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। जेनेदं भूतं भुवना भविक्यत्परिगृहीते ममृतेन सर्वं जेन जग्नस्तायते सप्तहोतान् तन्मे मनः शिवसङ्कल्पमस्तु। जस्मिन् ऋचः सामजजुगुं जस्मिन् प्रतिष्ठिता रथनाभा विवारः जस्मिन् श्रीतगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारथीरसस्वानिव जन्मुख्याने नीयते भीषुभिर्वाजिन इव हृत्प्रतिष्ठं जद तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ मा सहस्रशीरिका पुरुषः सहस्राक्षः सहस्रपादा स भूमिगुं सर्वसभृतमत्यतिष्ठदशाङ्गुलं मा पुरुष एवेदगुं सर्वं यद्भूतं यच्च उतामृतत्वशेषानो यदन्येनातिरोहति एतावांश्च महिमातो जायांश पुरुषः पादोऽस्यापि सवा भूतानि त्रिपादस्यान्मृतं दिवि त्रिपादूर्ध उदयः पादो स्नेहा भवत् पुनः ततो भिगवं विक्रामत् शासनान् शने अभि ततो विराड जायत विराजो अधिपूरुषः स जातो अन्त्यारिष्ट पश्चात् भूमिर्मथो पुरः तस्मात् अग्न्या सर्वभूताः संभृतं चक्रेवायव्या नारायण्या ग्राम्यांशये तस्मात् अग्न्या सर्वभूतरिचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्माद्यादु तस्मादजायता तस्माद् स्वा अजायन्त एके शोभयादतः गावो हजग्निरे तस्मात् तस्माज्जाता अजावयः तं यज्ञं बर्हिखिन् प्रौक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिकयश्च ये यत्पुरुषं व्यदधुः कथिताभ्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरोपादा उचैते ब्राह्मणोषमुखमस्यासीत्। मुखमासीत् बाहुराजन्यः कृतः पुरो तदस्य यद्वैश्यः पृथिव्यां शूद्रो अजायत चन्द्रमा मनसो जातृक्षोः सूर्यो अजायत सोत्राद्वायुष अग्निरजायत नाभ्या आसीदन्तरिक्षगुं शेषणोर्द्यौः समवर्तत पृथिव्या भूविदिशः श्रोत्रात् तथा लोकान् अकल्पयन्न यद्पुरुषेण विघा देवा जुग्नमतन्वद वसन्तो ग्रेक्म इदमः सारद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमितः कृताः देवा यज्ञन्तन्वान अवृणन् पुरुकं पशुं मा जग्नेन जगमयन्तान सत्मान्नां माम कामानागुंशे पुत्रहन् वाजिनान् वाजिनान् जत्रुधायान् जयन्तु घोखाः अस्माकमिन्द्रसमिधे खुद्वजे खवा जयन्तो अस्माकं वीरा उत्तरे भवन्तस्मा उदेव अविखा अवेको अभिखाञ्चितं प्रबलो भयन्ति गृहाणाङ्गान्यप्ये परेहि अभिप्रेहि निर्दहितो शोकैरन्ध्रैनामित्रान्तमसा सचन्ताम् अवसृष्टा परापता सर्वे ब्रह्मशगुंसिते गच्छान् मित्रान् प्रपद्य स्वामागञ्चनोच्छिखः प्रेता जयता नर इन्द्रो वः शर्म चक्षुतो उग्रावः सन्तु बाहवो जिथा सतः असौ जौषेना मरुतः परेखामभ्यैति न ओजसा स्पृधमाना ताङ्गुहत तमसा प्रवृतेन जथामि अन्यो अन्यन्न जानन चत्रबाणाः शम्बदन्ति कुमाराभिषिका इव तन्न इन्द्रो बृहस्पति शर्म चक्षतो विश्वाः शर्म चक्षतो मर्माणि ते वर्मणाशादयामि सोमस्वराजामृतेनानुवसाम पुरर्वरीयो वरुणते कृणोतु जयन्तन् मदन्तो हरिः ॐ मा बिभ्राट् बृहत् पिबतु सौम्यं मद्वायुर्धदज्ञापता वा विहृतं मा वातजूतो जो अभिरक्षति मना प्रजाः पुपोख पुरुधा विराजति उदित्यञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं मा जेना पावकचक्षसा भुरण्यन्तञ्जनान् अनुतं वरुणपश्यसि देव्यावद्वर्गो आगा सगुं सूर्यत्वचा मध्वजवं समञ्जाते तं प्रत्नथायं वश्चित्रं देवानां मा तं प्रत्नथा पूर्वथा विश्वथे मथा ज्येष्ठतातिम्बरहि खदगुं स्वर्विदं मा प्रतीचीनं वृजनन्दोहसे धुनीमा सुञ्जयन्वनुया सुवर्धसे अयं वेनश्चूदे प्रश्निर्भा ज्योतिर्जरायुर्जसो विमाने इममपागुं सङ्गमे सूर्यससि सुन्न विप्रमतिभिरिहन्ते चित्रं देवाना मुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्तुकश आन इडाभिवस्ते सुसस्ते विश्वानरः सविता देव एतो अपि जथा जुवानो मत्सथानो विश्वं जगदभिपृथ्वे मनीखा यद्यद्यकच्वृदहन् सूर्यः सर्वं तदिन्द्रते वशे तरणी विश्वदर्शतो कृतशिसूर्यः विश्वमाभारोषिनं मातसूर्यस्य देवत्वं महित्वा मद्याकृतोर्विततगुं सञ्जभारा यज्ञेक्तयुग्धहरितः सधस्तादादात्रिवा सनस्तमस्मैः तन्मित्रस्य वरुणाभिचक्षे सूपो कृणुते द्यौरूपस्थे अनन्यमन्यद्रुपदस्य पाजः कृष्णमन्यधरितः सम्भरन्ति बणमहां हसि सूर्या बडादित्यमहां हसि महस्ते सतो महिमापनस्य देवता देवमः हसि पश्रूयश्रावमः हसि सत्रा देवमः हसि मह्ना देवानां सूर्यः पिरोहितो बिभृज्योतिर्दाभ्यां त्रायन्त इव सूर्यं विश्वे निभक्षत वसूनि जाने जनमान ओजसा प्रतिभागनदेदितं मा अद्या देवा उदिता सूर्यस निरगुंहसः प्रपिता निरुतात तन्नो मित्रो वरुणो मामहन्दितिः सिन्धु पृथिवी उदद्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नामृतं मर्त्यञ्च हिरण्ययेन सवितारथेन देवो जातिभुवनानि पुष्यन्न ॐ भू ॐ भुव ॐ स्वः ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया न सन्तमया गिरिचन्ताभिचाकशेः जामि कुङ्गिरिसन्दहस्ते विभृस्तवे शिवाङ्गिस्ततां कुरु माहि कुंशेः। स्वगिरि साक्षावदामशे जथाना सर्विजतगुं सुमना असता अध्यवोचादधिवक्ता प्रथमो देव्योऽभिकक अहिंस सर्वांश धान्यो धराचि परासुवः असौ जताम्रो अरुणा उत्रप्रभुः शुभङ्गला जय चैनगुं रुद्रा अभितो दिक्षुषिता सहस्रसो वैखागुं हेड ईमहे असौ चोपसर्पतिरीलग्रीवो विलोहितः उतैरङ्गोपा अदृशन्रजसन्नुजयार्तः नमस्तु नीलग्रीवाय सहस्राक्षाय मेढुके अतो ये अस्तु सत्त्वारो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्यमुभरो रार्त्योर्जाम्मा जासते हस्त इखवा पराता भगभो वपः विचन्धनुः कप्रदिनो विशल्यो बाणवा उत अनिशन्यजान् आभुरषणिखङ्गतिः जातिर्हेतिर्मिढुमहस्ते बभूव ते धनुः तस्मान् विश्वत्मक्ष्मया परिभुजः परिते धन्वोर्हेतिरस्मान् विणुते विश्वता असोजसा विकुदिस्ता पहर्स्ते दिते हितं मा अवतदनुशकं शतशते कुते निशल्यमानशुमना भवः नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धनवने मानो महन्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानुपदेः पितरं मोदमातरं मानः प्रियस्वान् वो रुद्रीरिख मानस्तोके तनये मान आयुखी मानो गोकुमानो अस्मे कुरीरिखः मानुभीरानुद्रभावधीनो रे हविकमन्दः शतमितवा हवामहे हरिः ॐ मा स्वस्ति न इन्द्रो वीतस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पय ओषधीको पयोदपयन्तरिक्षे पयोदाः पयस्वतिः प्रतिशः सन्तो मह्यं मा विष्णोरराटमसेर्विष्णो स्वप्ने स्थो विष्णो सुरसे विष्णो ध्रुवसे वैष्णवसे वैष्णत्वा अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुण देवता। ॐ सद्यो जातां प्रपद्यामि सद्यो जाताय वे नमो नमः। भवे भवे नाति भवे वस्त्वां मां भवद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः। रुद्राय नमो श्रेष्ठाय नमो रुद्राय नमः। कालाय नमः। कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथाय नमः। सर्वभूतदमनाय मनो मनोन्मथाय नमः। अघोरेभ्यो घोरेभ्यो घोर घोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते स्तु रुद्रेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरं सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो मा। ॐ शिवो नाम स्विदधिपते पिता नमस्ते अस्तु मामाहि गुंशेः निवर्तत्याम्या युधेनास्प्रजाय रास्तपोखाय सुप्रजाय स्तुवीर्जाय विश्वानि देव सावितृदुरितानि परासुव युधभद्रन्तन्न आशुव। द्यौः शान्तिरन्तरिक्षगुं शान्ति पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्स्वे देवा शान्तिर्म शान्ति सर्वगुं शान्ति शान्तिरेव श्यामा शान्तिरेधे। ॐ सर्वेषां वा एकत्वेदानां गुं रसो यस्तां सर्वैखामैवेन वेदानां गुं रसेन सिञ्चते। शान्तिः शान्तिः सुशान्तिर्भवतो सर्वारिष्ठा सुशान्तिर्भवतो। यदक्षरं प्रभ्रष्टां मात्रा हीनं च भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वरः। भगवते शां सदाशिवेभ्यो नरदेश्वराय महादेवेभ्यो नमो नमः। अनेन कृतेन अर्चनेन श्रीरुद्राभिषेककर्मणा श्री भवानी शंकर रुद्रदेवता प्रियता नमः। श्री शाम्ब सदाशिवार्पणमस्तु। फिर जल थोड़ा खाली करवाएंगे इस पात्र का और फिर भगवान को शुद्ध जल से। मम यदक्षरं प्रदभ्रष्टां मात्रा हीनं चेत् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वरः। इन्द्राय नमः शुक्राय नमः स्तवे नमो नमः। यजमानीन काम दुक्षाः लगा लेंगे।